ॐ नमो भगवते वासुदेवाय। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तथा देवो भगवान् देवकीसुतः। अमृतांशोद्भवो बीजं शक्तिर्देवकी नन्दना त्रिसामा हृदयं तस्य शान्त्यर्थे विनियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। केशवः पातु मे पादौ जङ्घे नारायणो मम। माधवो मे कटिं पातु गोविन्दो गुह्यमेव च। नाभिं विष्णुस्तु मे पातु जठरं मधुसूदन। उरस्त्रिविक्रमः पातु हृदयं पातु वामन। श्रीधरः पातु मे कण्ठं हृषीकेशो मुखं मम। पद्मनाभस्तु नयने शिरो दामोदरो मम। एवमेतानि नामानि जपकाले विशेषतः विन्यसेदात्मरक्षार्थं सर्वमङ्गलसिद्धये। अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्र महामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषि अनुष्टुप् छन्द। श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता। अमृतांशोद्भवो भानुरिति बीजं देवकी नन्दनस्रष्टेति शक्री। उद्भवक्षोभणो देव इति परमो मन्त्र। शङ्खभृङ्नन्दगी चक्रेति कीलकम्। शार्ङ्गधन्वा गदाधर इत्यस्त्रम्। रथाङ्गपाणिरक्षोभ्य इति नेत्रम्। त्रिसामा सामगः सामेति कवचम्। आनन्दं परब्रह्मेति योनि। ऋतुः सुदर्शनकाल इति दिग्बन्धः। श्रीविश्वरूप इति ध्यानम्। श्रीमहाविष्णुप्रीत्यर्थे समस्तपापक्षयार्थे सहस्रनामजपे विनियोगः। ॐ नमो भगवते वासुदेवाय।